गौः प्रश्निरक्रमीत सदन्मातरं पुरः पितरं च प्रयन्स्वः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। वर्णेभिः शृणुयाम देवा भद्रां पश्येमाक्षभिर्यजत्रा स्थिरैराङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यशेमहि देवहिताञ्जदायुः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। तः प्रथमञ्जायमान उद्यान समुद्रादुतवा पुरीखात शेनस्य पक्षा हरिणस्य बाहु उपस्तुत्यं मयि जातन्ते अर्वन्ना स्वस्कन्दाय नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। दह प्रथमञ्जायमान उद्यान समुद्रादुतवा पुरीखात शेनस्य हरिणस्य बाहु उपस्तुत्यं मयि जातन्ते अर्वन्ना सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। सोमप्रते तव मनस्तनूको विप्रतः प्रजावन्तः सचेमहि। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। स शम आत्मा च मे तनुश्च मे शर्म च मे पर्म च मेऽङ्गानि च स्तेनि च मे परुकुङ्कि च मे शरीराणि च म आयुष्य मे जरा च मे यजनेन कल्पन्तां मा। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। जे के च पृथिवीमनुजे अन्तरिक्षे जे दिवि तेभ्यः सर्वेभ्यो नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि। रघोरा पापकाशिनी तया न सन्वाशन्तमया गिरिशन्तापि चाकशीः शिखा मात्यर्णवेऽन्तरिक्षे पवा अधीतेखाकुसहस्रयोजने वधन्वानि तन्मसि। सहस्राणि ये रुद्रा अधिभूम्यां तेखाकुसहस्रयोजने वधन्वानि तन्मसि। वयगुंसोमप्रते तव मनस्तनूको विप्रतः प्रजावन्तः सचेमहि प्रभुर्मत् बकञ्जयामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्। तिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। तृतीयनेत्रे श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च कर्णयोः। हस्तोके तनये मान आयुकिमानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रवा वधीरे विक्मन्तः सदमित्वा हवामहे नासिकयोः। अवतत्य धनुष्वगुं सहस्राक्षशदे कुदे निषीर्जशल्यानां मुखा शिवो नः सुमना मुखे परिवञ्चते स्थायुनां पतये नमो नमो निखङ्गिण इकुदिमते तस्कराणां पतये नमो नमः। श्रीगायभ्यो जिगांसभ्यो मुष्णदां पतये नमो नमो सीमद्भ्यो नक्तञ्चल विकृन्तानां पतये नमः। नीलग्रीवाः शितिकण्ठादिबगुं रुद्रा उपश्रिताः तेखां सहस्रयोजने वधन्वानि तन्मसि। तताय कृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहु प्रचरन्ति श्रीकास्तानि खङ्गिणः तेखां सहस्रयोजने वधन्वानि तन्मसि। च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च पुण्याय च।
पर्णाय च पर्णशदाय च नम उद्गुल्माणाय च विनते च नम आकिरते च प्रकिरते च नम इकुभ्यो धन्कृतश्चवो नमो नमो वः गिरिकेभ्यो देवानागुहृदयेभ्यो नमो विचिन्नकेभ्यो नमो विचिणकेभ्यो नम आनिरेहतेभ्यः हृदये नमो गणेभ्यो गणपतिविश्वमो नमो नमो व्रातेभ्यो व्रातपतिविश्वमो नमो नमो कृतेभ्यो कृतपतिविश्वमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः पृष्ठे हितनमस्ते अस्तु भगवः जास्ते सहस्रगुङ्गे तयोन्यमस्मन्निवपन्तुताः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च दक्षिणक्षौत्रापे दरिद्रनीललोहित आसां प्रजानामेकां पशूनां मा भेर्मा रोमोचनः किञ्चन ममतावाक्षौ समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते तस्मै देवाय हविखापिते मा मीढुष्टमश सुमना भव परमे वृक्षायुधन्निधाय कृतिं वसान आचर पिनाकं विप्रदागहि कट्याम् शिस्वदितिस्ते पिता नमस्ते अस्तु माहि पुंसेः निवर्तयाम्यायुकेन्न यप्रजननाय राय स्पोखाय सुप्रजास्वाय सुवीर्याय उपस्थे यतवसे कपर्दिने क्षयद्वीराय प्रवरामहे मतिः जथाशमसद्विपदे चतुपदे विश्वं पुष्टङ्ग्रा अस्मिन्ननातुरम् तोर्जेत्वावायवस्तदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायत्वमग्न्या इन्द्राय भागं प्रयाव रणमीवा अयक्ष्मामावस्तेन ईशतमाघशगुंसो ध्रुवा अस्मिन् गोपतो स्यात् जयमानस्य पशून् पाहि वृष्णयोः महान्तमुतमानो अर्वकं मान उक्षन्तमुतमान उक्षितं मा मानो वदेहि पितरं मोतमातरं मा प्रियास्तन्वो रुद्ररीरिकः रुद्रभागः सहस्राम्बिकया तञ्जुगस्वाहैकते रुद्रभाग आगुस्ते पशु चान्वोः ये च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्वाय च नमो जगन्याय च पुण्याय ये च पामनाय च नमो बृहते च बर्हीयसे च नमो वृधाय च सवृते च नमो ग्र्याय च प्रथमाय च ऐलवृदा आयुर्जुदः ते खागुंसहस्रयोजने वधन्वानि तन्मसि चदधिवक्ता प्रथमो दैव्यो विकक अहिंच श्रमाञ्जम्बयन् सर्वाश्च जातु कराचिः परासुव कवचाम् च कवचिने च नमो वर्मिणे च परूथिने च नमः श्रुताय च श्रुतसेनाय च दुन्दुभ्याय च हनन्याय च धनुः कप्रदिनो विशल्यो बाणवामुत अनेशन्नस्य या इखव आपुरस्य निखङ्गद् धनुः सम्पदन्ति कुमारा विशिगा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु बाणः हितनमस्ते अस्तु भगवः जास्ते सहस्रगुङ्गे तयोन्यमस्मन्निवपन्तुताः खड्गः वन्तश्च भूया गुंशदिशो रुद्रावितस्थिरे ते खागुंसहस्रयोजने वदन्वानि तन्मसि दिग्वन्दनाम् महेशां रजत्किरणिमां चारुचन्द्रावतंसां रत्नाकल्पोज्ज्वलाङ्गां परशुमृगवरा भीतिहस्तां प्रसन्नां पद्मासीनां समन्तास्तुतममर्गणैर्व्याघ्रकृत्यं वसानां पाद्यं विश्ववन्द्यां निखिलभयहरां पञ्चवक्त्रां त्रिनेत्रां च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
वैभवे नमः बाहुभ्यामुदते नमः पापगाशिनी तया नस्तन्वा शन्तमया गिरिशन्ता विशाखशीः समर्पयामि शन्तस्ते विवर्गस्तवे शिवाङ्गिरित्रदां गुरुमायिगुंसेः पुरुहं जगत पाद्यं समर्पयामि अर्घ्याम् वागिरिशाच्छा वदामसि जधानः सर्वमिज्जगदयक्ष्मगुं सुमना असत विगग अहिष सर्वाङ्ग्यं वयं सर्वाश्च जातु धान्यो धराचिः परासुव समर्पयामि अरुण उत वभ्रुः सुमङ्गलः जय चैनगुं रुद्रा अवितो दिक्षु श्रिताः सहस्रशु वैखागुङ्गेड ईमहे पृथिव्यां पय ओखधिकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम् शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि अकारिखं जिष्णोरस्य वाजिनः सुरभिनो मुखाकरप्रण आयुगुङ्गितारिखत शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि वहतु मे तवा उअञ्जञ्जाना अविचाकशीमि यत्र सोमः सूयते यत्र जज्ञो घृतस्य धारा अवितत्पवन्ते घृतस्नानान्ते शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि ऋतायते मधुक्षरन्ति सिन्धवः माद्वीर्णः सन्तु खदीः मधुनक्तमुतो मधुमत्पार्थिवगुङ्ग्रजः मधुद्यौरस्तु नः पिता मधुमान्यो वनस्पतिर्मधुमा अस्तु सूर्यः माद्वीर्गा भवन्तु नः रसमुद्वयसगुं सूर्ये सन्तगुं समाहितम् अपागुरसस्य जो रसस्तम्भो गृह्णामित्तममुपयामग्रहीतोऽसीन्द्राय त्वा जुष्टं गृह्णाम्ये योनिरिन्द्राय त्वा जुष्टतमम् जलं समर्पयामि ते विश्वतः सोमकृष्ण्यं भवापादस्य सङ्गते शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि विश्वावसुः परिणतातु विष्णुस्याविष्टै जनमानस्य परिवीरस्य किरीटपीडितः गन्धोदकस्नानान्ते शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि जयामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिस्नानान्ते शुद्धोदकस्नानान्ते आचमनीयं जलं समर्पयामि सर्वशुद्धवालो मणिवालस्त आश्विनाः शेताक्षोरुणस्ते रुद्राय पशुपतये कार्णाजामा अवलिप्तारौद्रा नभो रूपा आचमनीयं जलं समर्पयामि ते गन्धाक्षतपुष्पाणि समर्पयामि नमस्करोमि समर्पयामि नमस्करोमि
ओम नमस्ते रुद्रमन्यो दैवै नमः। बीच में रखना थोड़ा सा नीचे शंकर जी प्रियंगवश्यमेणवश्यमे श्यामाकाश्यमे नीवाराश्यमे गोधूमाश्यमे मसूराश्यमे जनेन कल्पन्ताम् संगा
वर्णाय च पर्णशलाय च नमः कुर्माणाय चाभिनते च नमः आकिरते च परिहते च नमः इकृभ्यो धन्कृतशवो नमो नमो वहाकिरिकेभ्यो देवानां हृदयेभ्यो नमो विष्णुकेभ्यो नमो विष्णुकेभ्यो नमः आनिर्हतेभ्यः समर्पयामि नमस्करोमि देवतन्तन्मयित्वं मदया कर्तोर्विततपुं संजभारजदेदयुक्तमरितं सदस्तादात्रात्रिवासस्तनुते शिवस्मै समर्पयामि जा सकते हो असपत्नमो सुवदमं महते क्षत्राय महते ज्येष्ठाय महते जानराज्यायेन्द्रसेन्द्रियाय इमम मुख्यपुत्रम मुख्यै पुत्रमस्यै विषये करोमि राजा सोऽस्माकं ब्राह्मणानां राजा प्रत्यक्षदीपं दर्शयामि स्वन्तरा सुपर्णो धावते दिवि रहिं विशङ्गं ॐ नमः श्रीगुङ्गैरेति कविप्रदम् नैवेद्यम् नस्य नो दैन्यनमेवस्य शुभिणः प्रदातारन्तारि गौर्जन्मो देविपदे चतुपदे पानाय स्वाहा प्यानाय स्वाहा उदानाय स्वाहा और रख दो दो बार रुक जाना जरा वर्मा जी शर्मा जी गरीबों का सुनना पूरा पूरा नहीं तो देख लो Amen.